ಓಂ ಅಸ್ಮದ್ಗುರುಭ್ಯೋ ನಮಃ. ಆಪದಾಮಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ ಲೋಕಾಭಿರಾಮಂ ಶ್ರೀರಾಮಂ ಭೂಯೋ ಭೂಯೋ ನಮಾಮ್ಯಹಂ. मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि. जय श्रीमन्नारायण. श्रीमद्रामायणे सुन्दरकाण्डे अथ त्रयोविंशः सर्गः. రాక్షసాంగనలు సీతను బుజ్జగించడం. ఇత్యుక్త్వా మైథిలీం రాజా రావణశత్రురావణః సందిశ్య చ తతః సర్వాన్ రాక్షసీ నిర్జగామః. నిష్క్రాంతే రాక్షసేంద్రే తు పునరంతః పురం గతే రాక్షస్యో భీమరూపాస్తాం సీతాం సమభిదుద్రువుః. ततः सीतामुपागम्य राक्षस्यः क्रोधमूर्च्छिताः पदं परुषया वाचा वैदेहीमिदमब्रवन्. पौलस्तस्य वसिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे. ततस्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधमतां राक्षीं सीतां करतलोदरीम्. प्रजापतीनां षण्णां तु चतुर्धो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः. पुलस्त्य तु तेजस्वी महर्षिर्मानसः सुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः. तस्य पुत्रो विशालाक्षी रावणस्य शत्रुरावणः. तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि. मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे. ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपान् मार्जरः सदृशेक्षणाम्. येन देवास यत्रिंशत् देवराजश्च निर्जिताः. तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि. ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्च्छिता वत्सयन्ती तदा घोरम् इदं वचनमब्रवीत्. वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किं न लप्स्यसे. प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः. समृद्धं श्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः. अन्यादविकटा नाम राक्षसी वाक्यमब्रवीत्. असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिता समरे येन स ते पार्श्वमुपागतः. तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसे धमे. ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत्. यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वादिस्मायतापाङ्गे किं त्वं तस्य न तिष्ठसि. पुष्पवृष्टिं च तदगो मुमुचुर्यस्य वै भयात् शैलास्य शुभ्रपानीयं जलदाश्च यथेच्छति. तस्य नैऋतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्धे रावणस्य हि. साधु ते तत्पतो देवी कथितं साधुभामिनी गृहान सुस्मिते वाक्यं
अन्यथा न भविष्यसि साधु ते तत्त्वतो देवी कथितं साधुगामिनी गृहानसुस्मिते वाक्यम् अन्यथा न भविष्यसि इत्यादृशे श्रीमद्रामायणे वाल्मीकिये श्रीमत्सुन्दरकाण्डे 13 सर्गः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम्। जय श्रीमन्नारायण।